బీకేగూడ ఎస్ఆర్ నగర్ దాసారం బస్తీ హనుమాన్ టెంపుల్లో ఈరోజు ఆదివారం సంకటహర చతుర్దశి సందర్భంగా స్వామివారికి ముందుగా అభిషేకము, అనంతరం అర్చన, హారతులు, శివేశ్వర స్వామి పూజ. ఓం శ్రీ గణేశాయ ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సంకటహర పర్వదిన जायामि गानमवामि आश्रम वायोः वाद्यं हस्तयोः अर्घ्यं श्रीमद्योतं धारकां करोतः काय महायकदन्ताय महाकविराय महाभो जगदार्थिकाय महासम्भूषण महागणाय महाभो विघ्नराजमन्दो मुनिर महाभो कर्मचितो मुनिर महाभो वक्रतुण्डाय नमः भानो सन्तमयं श्री महागणाय श्री महा वरदतो मुनिर महाभो भूतस्मः ओजोत्तिमयो प्राणाय स्वाहा प्राणाय स्वाहा ब्रह्मणे नमः नैवेद्यं निवेदयामि ओम धन्यवाद पूर्णं संक्रामे सर्वकारेषु विघ्नस्तस्मजायते एकदन्ता विद्महे वक्रतुण्डा महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देवा सर्वकारेषु सर्वदा एतावानस्य महिमा अतो जागाङ्गुरुषपुरुषः वायुष्मन्तात्वं माङ्गयस्त्वं जन्मयः त्वम् आनवयस्त्वं ब्रह्ममयः प्रपञ्चवरदम् अस्मै यदानमोचितध्वजम् रक्तं लम्बोदरं शूर्पकर्णं रक्तवासनं भक्तानुकं जयं नमस्ते अस्तु लम्बोदराय शिवन्ताय श्रीमन्तमूर्तये नमो नमः सहस्रयशा पुरुषः सहस्रपादो जातो अत्यरिष्टताः अष्टापुरुषेण हविषाः देवायज्ञमतन्मतः वसन्तो हत्यासीतावर्णं दाता प्रत्यानुदाजहार चक्रप्रविष्मान् जातः नमोर्चाय ब्राह्मये अजं ब्राह्मञ्जनयन्तः देवाग्रे भक्तिं च सर्वाण्यकृतमे गृहातो गन्धद्वारा नित्यपुष्टाङ्करेशिनीं अक्षरा परमे व्योमन्नो अपवाहाय नमः गुरुं पूजयामि हेरम्बाय नमः कटं पूजयामि लम्बोदराय नमः मदं पूजयामि जगन्नाथाय नमः नाभिं पूजयामि गणेशाय नमः हृदयं पूजयामि स्थूलकण्ठाय नमः कण्ठं पूजयामि ब्रह्मास्कन्धं पूजयामि वाचास्ताय नमः हस्तं पूजयामि गजवक्त्राय नमः वक्त्रं पूजयामि दन्ताय नमः दन्तान् पूजयामि नासाग्रौमात्काय नमः नासिकां पूजयामि सूर्याय नमः नेत्रं पूजयामि शाश्वताय नमः सर्वण्णाङ्गानि पूजयामि गजाननाय नमः ओम गणाध्यक्षाय नमः ओम दक्षाय नमः ओम उदारज्ञाय नमः ज्ञानो विघ्नकर्तनो विघ्नहन्त्रे नमः ओम विश्वनेत्रेणो विराट वाक्पदेनो शृङ्गाय नमः सिद्धवक्त्राय नमः शुभप्रियाय ओम शीघ्रकारिणे ओम शाश्वताय ओम बलवान्विताय नमः ओम बलोदत्ताय नमः ओम भक्तन्ते नमः ओम भावकम्माय नमः ओम भवात्मजाय नमः ओम अग्रगामिने नमः ओम मन्त्रकृते नमः ओम चामे करप्रभाय नमः ओम सर्वाय नमः ओम सर्वोपास्याय नमः ओम सर्वकर्त्रे नमः ओम सर्वनेत्रे नमः ओम सर्वसत्यप्रदाय नमः सर्वताय नमः ओम कुमारगुरुवे नमः ओम कुञ्जराजमञ्जनाय नमः ओम कान्तमते नमः ओम दुर्गमते नमः ओम कामने नमः ओम ब्रह्मचारिणे नमः ओम ब्रह्मरूपे नमः ओम ईश्वर्यकारणे नमः ओम ततोत्काय नमः ओम विकारकारिणे नमः ओम विश्वतीयप्रदाय नमः ओम श्री महागणाधिपतये नमः
हस्तप्रक्षालनापादौ प्रक्षालयामि महाराजाय नमः। ओम तद्वायु ओम तदात्मा त्वं यज्ञस्त्वं वषट्कारस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् साईनाथाय विद्महे दत्तरूपाय धीमहि तन्नो साईनाथः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गं प्रचोदयात् साक्षात् श्री महागणाधिपति वरसिद्धि विघ्नेश्वर स्वामिने नमः। सुवर्ण दिव्य मंत्र पुष्पं समर्पयामि यदा स्थानात्मा प्रदक्षिणं नमस्कारान् मंत्रहीनं शक्तिहीनं क्रियाहीनं भक्तिहीनं यत्पूजितं मया देव परिपूर्णं तदास्तु मे अनया ध्यान आवाहन षोडशोपचार सर्वात्मिक संकटहर चतुर्थी पर्वदिनीनां चंद्रदर्शन अनंतरे पूजार्चना संपूर्णः। ఈరోజు రాత్రి 9 గంటలకు అన్ని కలిసి కొంచెం జై